अपि अधिकारः अभ्युपगम्येत न चैवं सम्भवति कथम् असो आदित्यो देवमधुः इति अत्र मनुष्य आदित्यं मध्वाध्यासेन उपासीरन् देवादिषु हि उपासकेषु अभ्युपगम्यमानेषु आदित्यः कम् अन्यम् आदित्यमुपासीत पुनश्च आदित्य व्यपश्रयाणि पंचरोहितादीनि अमृतानि उपक्रम्य क्रमेण जीवन्ति इति उपदिश्य सयदेवमृतं वेद वसूनामेवैको भूत्वा अग्निर्मुखेन एतदेवमृतं इत्यादीनां वस्वादि उपजीव्यानि अमृतानि विजानतां वस्वादि महिमा अप्राप्तिं दर्शयति वस्वादयस्तु तान् अन्यान् वस्वादीन् अमृतोपजीविनः विजानीयुः कं वा अन्यं वस्वादि महिमानं प्रेप्स्येयुः तथा अग्निः पादो वायुः पादः आदित्यपादो दिशपादः वायुर्वायुसंसर्गः आदित्यो ब्रह्मविद्यादेशः इत्यादिषु देवतात्मोपासनेषु न तेषामेव देवतात्मनाम् अधिकारः सम्भवति तथा इमामेव गौतमं भरद्वाजः इत्यादिषु अपि ऋषिसम्बन्धेषु उपासनेषु न तेषामेव ऋषीणाम् अधिकारः सम्भवति। ओम ज्योतिषीवाच ओम ज्योतिषीवाच कुतश्च देवादीनाम् अधिकारः यदिदं ज्योतिर्मण्डलं द्युस्थानम् अहोरात्राभ्यां भ्रमज्जगत् अवभासयति तस्मिन् आदित्यादयः देवतावचनाः शब्दाः प्रयुज्यन्ते लोकप्रसिद्धेः वाक्यशेषप्रसिद्धेश्च न च ज्योतिमण्डलस्य हृदयादिना विग्रहेण चेतनतया अस्तित्वादिना वा योग अवगन्तुं शक्यते मृदादिवत् अचेतनत्व अवगमात् एतेन अज्ञादयोः व्याख्याताः स्यादेतत् मंत्रार्थवाद इतिहास पुराणलोकेभ्यः देवादीनां विग्रहवत्वादि अवगमादयः उदयम् अदोषः इति चेत् जोड़ना है न इति उच्यते न हि तावत् लोको नाम किंचित् स्वतन्त्रं प्रमाणम् अस्ति प्रत्यक्षादिभ्यः एव हि अविचारित विशेषेभ्यः प्रमाणेभ्यः प्रसिद्धि अनर्थो लोकात् प्रसिद्ध्यति इति उच्यते न च अत्र प्रत्यक्षादीनाम् अन्यतमं प्रमाणम् अस्ति इतिहास पुराणमपि पौरुषेयत्वात् प्रमाणान्तर मूलताम् आकाङ्क्षति अर्थवादाः